श्री एर्मे भजतु अलक्ष्मी एर्मे नश्यतु मनसक्का ममातु जन्माच सत्यमजीवहे अदोरारुम्रोपमन्नस्य मयि श्री श्रीरामचन्द्रः तद्धमेन प्रजा भूतामयि सम्भवदधना श्रियं माते मे कुले मातरं पद्ममालिने आपदेवे मातरं श्रियं माते मे कुले आद्रां पुष्करणे सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः तामावः जातवेदो लक्ष्मीमपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वां विन्देयं पुरुषाणं यस्य च प्रयतो भूत्वा युरायाज्यवन्वहं प्रियं वन्दधच्छं च श्रीकामस्य कृतं जपेत् आनन्दगद्धमच्चैव जिह्वेत इति विश्रुताः भुजयस्ते त्रयपुत्रा स्वयं श्रीदेवी देवता पद्मासने पद्मभूरो पद्माक्षे पद्मसम्भवे पद्माम्बरसपद्माक्षे येन सौख्यं लभाम्यहम् अश्वधायि च भूतायि धनधायि महाधने न क्रोधो न गवाच्छव्यं न लोभो नाशि भामतिः